नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम लकारों के बारे में जानकारी प्राप्त कर रहे थे। लट आदि 6 लकारों का प्रयोग किस प्रकार से किया जाता है यह भी हमने सीखा। आइए इस पाठ में हम दूसरे लकारों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे सर्वेषां हार्दं स्वागतम्। पूर्वतनपाठे वयं लकाराणां विषये चिन्तनं प्रवर्तयन्तः आस्म। 10 लकाराः सन्ति इति वयं ज्ञातवन्तः। तेषु केषाञ्चित् लकाराणां विषयमपि ज्ञातवन्तः। तत्र केचन लकाराः कालवाचकाः इति ज्ञातवन्तः। वर्तमानकाले, भूतकाले, भविष्यत्काले च के के लकाराः उपयुज्यन्ते इत्यपि ज्ञातवन्तः। अद्य अन्येषां लकाराणां विषये किञ्चित् ज्ञानं प्राप्नुमः। लकारशृङ्खलायाम् अग्रे अस्ति लिङ् लकारः। पूर्वतनपाठे एव वयं ज्ञातवन्तः यत् लिङ् लकारः द्विविधः भवति, विधिलिङ्, आशीर्लिङ् इति। तत्र विधिलिङ् लकारः कस्मिन् अर्थे प्रयुज्यते इति चेत् विद्यादिषु अर्थेषु विधिलिङ् आशीर्लिङ् इति। वदन्तु। समीचीनम्। एवं द्विधा विभागः अस्ति। अत्र विधिलिङ्गः प्रयोगः कस्मिन् अर्थे इति चेत् विद्यादिषु अर्थेषु। तन्नाम विद्यादिषु बहुषु अर्थेषु लिङ्गलकारः प्रयुज्यते। के ते अर्थाः इति चेत् विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इति। एतदेव इदानीं विभज्य क्रमशः जानीमः। प्रथमः अर्थः अस्ति तत्र विधिः, अनन्तरमस्ति निमन्त्रणम्, अनन्तरमस्ति आमन्त्रणम्, अधीष्टः, सम्प्रश्नः, प्रार्थना, पठन्तु एकवारं। विधिः, निमन्त्रणम्, आमन्त्रणम्, अधीष्टः, सम्प्रश्नः, प्रार्थना। एतेषु एकैकस्यापि अर्थः कः इति जिज्ञासायां विधिः नाम भृत्यादेः प्रेरणं, निकृष्टस्य प्रवर्तनम्, आज्ञाकरणम् इति वक्तुं शक्नुमः। त्वम् उत्तिष्ठेः, भवान् गच्छेत्, तथा तस्य प्रयोगः। निमन्त्रणं नाम किम्? निमन्त्रणं नाम नियोगकरणं। वयं कस्यचित् आह्वानं कुर्मः, नियमेन सह यथा आगच्छेत् तथा नियोगकरणमेव निमन्त्रणम् इति कथ्यते। आमन्त्रणं नाम कामचारः, नाम कञ्चित् जनमुद्दिश्य भवान् आगच्छतु इति वदामः, सः आगच्छेत् अथवा कदाचित् न आगच्छेदपि, तत्र अस्माकं तात्पर्यं नास्ति। तस्मिन् अर्थे आमन्त्रणम् इति वदामः। ततः अग्रे अस्ति अधीष्टः। अधीष्टः नाम सत्कारपूर्वकः व्यापारः। सत्कारपूर्वकं कथनं यदस्ति तस्य अधीष्टः इति नाम अस्ति। अनन्तरमस्ति सम्प्रश्नः। सम्प्रश्नः नाम विचारः, तद्वा कर्तव्यम् एतद्वा इत्यादिरूपः विचारः एव सम्प्रश्नः। अन्ते च अस्ति प्रार्थना। प्रार्थना इत्यस्य अर्थं वयं जानीमः एव। एवं विद्यादिषु एतेषु सर्वेषु अर्थेषु लिङ् लकारः, विधिलिङ् लकारः प्रयुज्यते। भूधातोः विधिलिङ् लकारे किं रूपं भवति? भवेत् इति रूपं भवति। किं रूपं भवति? भवेत्। अन्येषां तु धातूनां गच्छेत्, पठेत्, लिखेत्, वदेत् इत्यादीनि रूपाणि भवन्ति। एतेषाम् उपयोगं कृत्वा एकम् एकं वाक्यं वदन्तु। भवान् आरम्भं करोतु। भवान् मम गृहम् आगच्छेत्। भवान् कोलाहलं न कुर्यात्। भवती शीतलजलं न पिबेत्। लता गृहपाठं लिखेत्। बहु समीचीनम्। बालः सर्वदा न क्रीडेत्। सः नृत्यं कुर्यात्। प्रकाशः वाक्यं स्मरेत्। भवान् दूरदर्शनं न पश्येत्। समीचीनम्। रमा फलं नयेत्। गणेशः क्रीडाङ्गणे क्रीडेत्। भवती गीतं गायेत्। श्रद्धे भवती सत्यं वदेत्। विधि, निमंत्रण आदि अर्थों में विधि लिंग लकार का प्रयोग किया जाता है। तत्पश्चात अस्ति आशीर्लिंग लकारः। अस्य लकारस्य भूधातोः रूपं भवति भूयात् इति। वदन्तु। भूयात्। भूयात् इति रूपं भवति। वाक्ये कथं प्रयोगः भवति? आशीर्वादं यदा कुर्मः तस्मिन् अर्थे आशिषि अस्य प्रयोगः। शुभं भूयात्, मङ्गलं भूयात्, शिवं भूयात् इत्यादि प्रकारेण आशीर्वादं यदा कुर्मः तस्मिन् अर्थे एतस्य लकारस्य प्रयोगः क्रियते। आशीर्लिंग लकार का प्रयोग तो आशीर्वाद इस अर्थ में किया जाता है। ततः अग्रे अस्ति लोट् लकारः। कः लकारः? लोट् लकारः। लोट् लकारे रूपं भवति भवतु। वदन्तु। भवतु। एतत् लोट् लकारस्य रूपम् अस्ति। कस्मिन् अर्थे प्रयोगः क्रियते? वस्तुतः विद्यादिषु अर्थेषु एव लोट् लकारस्य अपि प्रयोगः क्रियते। विधि निमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् इति सूत्रम् उक्त्वा अनन्तरं लोट् च इति उक्तमस्ति। तन्नाम एतेषु सर्वेषु अर्थेषु अपि लोट् लकारस्य प्रयोगः क्रियते इति तात्पर्यम्। किन्तु वयम् अस्माकं सौलभ्यनिमित्तं विध्यर्थे विधिलिङ्गलकारः, आज्ञार्थे विधिलिङ्गलकारः, प्रार्थना इत्यर्थे लोट् लकारः इति एकां व्यवस्थां कल्पितवन्तः। सामान्या व्यवस्था एषा। अतः वयं विशिष्य प्रार्थनावसरे लोट् लकारस्य रूपाणां प्रयोगं कुर्मः। वाक्यानि कथं भवन्ति? यथा विश्वनाथ कृपया अत्र आगच्छतु, श्रद्धे कृपया एतत् पुस्तकं पठतु, मित्र एकं वाक्यं वदतु, एवं वाक्यानि वयं वदामः। इदानीं भवन्तः अपि एकमेकं वाक्यं वदन्तु। विश्वनाथ मम गृहम् आगच्छतु। प्रसाद कृपया चायं स्वीकरोतु। समीचीनमस्ति। कृपया एकां लेखनीं ददातु। कृपया भवत्याः पुस्तकं यच्छतु। कृपया किञ्चित् कालं तिष्ठतु। रजनी कृपया उपहारं स्वीकरोतु। वयस्य श्वः भवान् ग्रन्थालयं गच्छतु। मित्र कृपया द्विचक्रिकां ददातु। समीचीनं। मनोहर कृपया स्वयं वदतु। गणेश, स्वल्पम् अपसरतु। समीचीनम्। पल्लवी, भवती नूतनवस्त्रं धरतु। श्रद्धे, कृपया किञ्चित् हसतु। एवं लोट् लकारस्य रूपाणां प्रयोगं भवन्तः सम्यक् ज्ञातवन्तः। विधि लिंग लकार का प्रयोग जिन अर्थों में होता है उन्हीं अर्थों में लोट लकार का भी प्रयोग होता है। व्यवहार में तो प्रार्थना इस अर्थ में लोट लकार का प्रयोग ज्यादातर होता है। लोट लकारः समाप्तः। दशसु लकारेषु इतः परं शिष्टः अस्ति लृङ् लकारः। कः लकारः? लृङ् लकारस्य प्रयोगः कुत्र क्रियते इति चेत् क्रिया यत्र निष्पन्ना न अभवत्, क्रिया निष्पन्नौ हेतुहेतुमद्भावे, यत्र हेतुहेतुमद्भावः अस्ति, कार्यकारणभावः अस्ति, तत्र लृङ् लकारस्य प्रयोगः क्रियते। प्रथमं रूपं वदामि, अनन्तरम् उदाहरणं दर्शयामि, तदा स्पष्टं भवति। रूपमस्ति अभविष्यत्। वाक्ये कथं प्रयोगः क्रियते इति चेत् यदि वृष्टिः अभविष्यत् तर्हि सुभिक्षः अभविष्यत्। कथं वाक्यमस्ति? यदि वृष्टिः अभविष्यत् तर्हि सुभिक्षः अभविष्यत्। एतस्य वाक्यप्रयोगः कीदृशः भवति वदामि। इदानीं बहु घर्मः अस्ति, महान् घर्मः, वृष्टिः नास्ति। यदि वृष्टिः अभविष्यत् तर्हि घर्मः न्यूनः अभविष्यत्। यदि वृष्टिः अभविष्यत् तर्हि घर्मः न्यूनः अभविष्यत्। वस्तुतः वृष्टिः न अभवत्, घर्मः न्यूनः न अभवत्, क्रिया न निष्पन्ना, क्रिया निष्पत्तौ। अनन्तरं हेतुहेतुमद्भावः अस्ति। यदि वृष्टिः भविष्यति तर्हि एषः न्यूनः भविष्यति, घर्मः न्यूनः भविष्यति, हेतुहेतुमद्भावः अपि अस्ति। अतः तादृशेषु अर्थेषु लृङ् लकारस्य प्रयोगः क्रियते। इतोपि द्वित्राणि उदाहरणानि वदामि। भवतः नाम किम्? मम नाम विश्वनाथः। विश्वनाथः अत्यन्तं कृशः अस्ति। यदि विश्वनाथः सम्यक् भोजनम् अकरिष्यत् तर्हि सः स्थूलः अभविष्यत्। भवत्याः नाम किम्? मम नाम अक्षता। अक्षता बुद्धिमती अस्ति? आम्। बुद्धिमती अस्ति। अक्षता यदि पठनं न अकरिष्यत् तर्हि सा मूर्खा अभविष्यत्। ज्ञातं वा? आम्, ज्ञातम्। बहु समीचीनम्। जहाँ क्रिया निष्पन्न नहीं हुई है, हेतु हेतु मद्भाव भी है, वहाँ ऋण लकार का प्रयोग किया जाता है। एवञ्च दशलकाराः के, ते च कस्मिन् कस्मिन् अर्थे उपयुज्यन्ते इति वयं सम्यक् ज्ञातवन्तः। एषः सर्वोऽपि विषयः अस्मिन् पद्ये सङ्गृहीतः अस्ति। श्लोकः एवमस्ति। लट् वर्तमाने लेट् वेदे भूते लुङ् लङ् लिटस्तथा विद्याशिशोश्च लिङ् लोटौ लुट् लृट् लृङ् च भविष्यति इति वयं वदामः। वदन्तु। लट् वर्तमाने लेट् वेदे, लट् वर्तमाने लेट् वेदे। लुङ् लिटस्तथा। भूते लुङ् लिटस्तथा। विद्याशिशोश्च लिङ्लोटौ। विद्याशिशोश्च लिङ्लोटौ। लुट् लृट् लृङ् च भविष्यति। लुट् लृट् लृङ् च भविष्यति। इदानीं भवन्तः एकवारम् एतं श्लोकं पठन्तु। लट्वर्तमाने लेट्वेदे भूते लुङ् लिटस्तथा। विद्याशिशोश्च लिङ्लोटौ लुट् लृट् लृङ् च भविष्यति। अर्थस्तु स्पष्टः एव अस्ति। लट् वर्तमाने, वर्तमानकाले लट् लकारः प्रयुज्यते। लेट् वेदे, वेदे केवलं लेट् लकारस्य प्रयोगः। भूते लुङ् लङ् लिट् इति त्रयः लकाराः प्रयुज्यन्ते। विद्याशिशोश्च लिङ् लोटौ, विद्यादिषु अर्थेषु एवमेव आशिषि च लिङ् लोट् लकारौ। भविष्यति लुट् लृट् लृङ् लकाराः, भविष्यदर्थे एते त्रयः लकाराः प्रयुज्यन्ते इति तात्पर्यम्। अत्र यद्यपि लृङ् लकारः भविष्यति इति उक्तमस्ति, भविष्यत्काले तस्य प्रयोगः अस्ति एव, तथापि कदाचित् भूतकालार्थेपि तस्य प्रयोगः दृश्यते। यथा रावणः सीतापहरणम् अकरोत्, अतः तस्य मारणम् अभवत्। यदि रावणः सीतापहरणं न अकरिष्यत् तर्हि तस्य मारणं न अभविष्यत्। तादृश अर्थेषु अपि तस्य प्रयोगः अस्ति। 10 लकारों के नाम और वे किस किस अर्थ में प्रयुक्त होते हैं, यह सब इस श्लोक में संकलित किया गया है। ददाति प्रतिगृह्णाति, ददाति प्रतिगृह्णाति, गुह्यमाख्याति पृच्छति, गुह्यमाख्याति पृच्छति, भुङ्क्ते भोजयते चैव, भुङ्क्ते भोजयते चैव, षड्विधं प्रीतिलक्षणं, षड्विधं प्रीतिलक्षणं, षड्विधं प्रीतिलक्षणम्। ददाति प्रतिगृह्णाति, गुह्यमाख्याति पृच्छति, भुङ्क्ते भोजयते चैव, षड्विधं प्रीतिलक्षणं, षड्विधं प्रीतिलक्षणं, षड्विधं प्रीतिलक्षणम्। अस्मिन् सुभाषिते प्रीतिलक्षणं किम् इति वर्णितम् अस्ति। यदि कस्यचित् जनस्य अन्यस्य विषये प्रीतिः भवति तर्हि सः कथं व्यवहरति? सः ददाति, तस्मै किमपि ददाति, प्रतिगृह्णाति, ततः किमपि स्वीकरोति च, एवमेव गुह्यमाख्याति, स्वरहस्यं यदस्ति तद् तं जनमुद्दिश्य कथयति, पृच्छति, तस्य रहस्यमपि एषः पृच्छति। अनन्तरं भुङ्क्ते, तस्य गृहं गत्वा एषः भोजनं करोति, तं च प्रीत्या गृहम् आहूय भोजयते च। एवं षड्विधं प्रीतिलक्षणं सुभाषितकारेण वर्णितम् अस्ति। इस सुभाषित में प्रीति का लक्षण का वर्णन किया गया है। मनुष्य को जिसके बारे में प्रीति है वह उसको कुछ देता है और उससे कुछ लेता है। अपने रहस्य को उसको बताता है और उसका रहस्य के बारे में पूछता है। उससे दिया गया खाद को खाता है और उसको खिलाता है। सुभाषितकार कहता है कि यह चह प्रीति लक्षण है। एकनाथः महान् भगवद्भक्तः। सः सर्वदापि हसन्मुखः तिष्ठति स्म। एतद् लक्षितवान् कश्चन वणिक् कदाचित् एकनाथस्य समीपम् आगत्य पृष्टवान्, श्रीमन्, भवान् सर्वदापि हसन्मुखः एव तिष्ठति, भवतः मनः प्रसन्नं भवति, भवतः प्रसन्नतायाः किं रहस्यम् इति। तदा एकनाथः उक्तवान्, मित्र, एतत्तु अहम् अनन्तरं कथयिष्यामि, किन्तु भवतः मुखदर्शनेन एव अहं ज्ञातुं शक्नोमि यत् भवान् इतः परं केवलम् एकसप्ताहपर्यन्तं जीविष्यति इति। एकनाथस्य वचनं श्रुतवतः वणिजः महत् दुःखं जातं, महती चिन्ता जाता, मृत्युभयम् उपस्थितम् इव। सः किमपि अनुक्त्वा ततः साक्षात् स्वगृहं प्रति गतवान्। ततः सः भोजनं न करोति, निद्रां न करोति, केनापि सह सम्भाषणमपि न करोति, मृत्युचिन्तायामेव दिनानि यापयति। एवमेव षड् दिनानि अतीतानि। सप्तमे दिने सः एकनाथस्य गृहम् आगतवान्। एतावता चिन्तया, दुःखेन, मृत्युभयेन च सः क्षीणः जातः आसीत्। तं दृष्ट्वा एकनाथः पृष्टवान्, मित्र, अस्मिन् सप्ताहे भवान् किं किं पापकार्यं कृतवान् इति। तदा वणिक् उक्तवान्, श्रीमन्, मृत्युः पुरतः एव उपस्थितः अस्ति, एवं सति कथमहं पापकार्याणि करवाणि? अतः अहं केवलं रामनामजपं कुर्वन् कालं यापितवान् इति। तदा एकनाथः तस्य सान्त्वनं कुर्वन् उक्तवान्, मित्र, भवतः मरणदिनाङ्कः अग्रे गतः अस्ति, तद्विषये चिन्तां न करोतु, परन्तु मृत्युः उपस्थितः अस्ति इति मत्वा निरन्तरं रामनामजपकरणेन मनः सर्वदा शान्तं तिष्ठति। अहमपि एतदेव करोमि, अतः एव मम मनः सर्वदा प्रसन्नं तिष्ठति। मम मनसः प्रसन्नतायाः रहस्यम् एतदेव इति। एकनाथस्य वचनं श्रुत्वा तस्य प्रसन्नतायाः रहस्यं च ज्ञात्वा सः वणिक् नितरां सन्तुष्टः अभवत्। अनन्तरं सः अपि तथैव आचरणं कृतवान्। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।